राम राम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। शारदा शारदाम्बोजवदना वदनाम्बुजे, सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत्, तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। असाध्य साधक स्वामिन् असाध्यं तव किं वद, रामदूत दया सिंधो मत्कार्यं साधय प्रभो। राम राम राम. Swagatam to all of you for today's class of learning to chant Vishnu Sahasranama Stotram. My sincere salutations, pranams to all the elderly people who are in this journey with us for the to learn to chant Vishnu Sahasranama Stotram. I guess in the last class we did learn from 41st sloka to 50th sloka in the Vishnu Sahasranama Stotram. So we will try to learn the next set of shlokas in today's class. It's that dhyana shlokas. शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं, पराशरात्मजं वन्दे सुकतातन्तपोनिधिम्। अथ ध्यानम् शिवानी। अथ ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां, मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः, शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः, आनन्दीनः पुनीयादरिनरिनगदा शङ्खपाणिर्मुकुन्दः। भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे, कर्णावाशाशिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः, अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः, चित्रं रम्यते तन्त्रिभुवन वपुषं विष्णुमीशं नमामि। शिवानी। ओं नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं, विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं, लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं, वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौशेयवासं
श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णु वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये I guess there is some network issue with at my end. So today there might be some lag behind. We'll try to see. We'll pray to God that the network issue gets resolved soon. Okay. Om Vishwam Vishnurvashatkaro Bhuta Bhavya Bhavat Prabhu Bhuta Krit Bhuta Bhridbhavaha Bhutatma Bhuta Bhavanaha Shivani Suprasadah Prasannatma सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुः जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिरः सिद्धिसाधनः वृषाहि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशोद्भवो भानुः शशिबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः Repeat the shloka. It is Shashabindu, not Shashibindu. Amritamshudbhavo अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः You're able to see the screen? Yes, sir. Yes, Mahoday.
So shall we continue? Ashokastaranastaaraha. अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गः हेतुर्दामोदरः सहः महीधरो महाभागः वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमः स्पष्टः तुष्टः पुष्टः शुभे क्षणः रामो विरामो विरतः मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेद्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधः वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः. Okay, I guess we had learnt till here. We will learn the next few slokas now. Shivani, श्रूयते वा? आं महोदय श्रूयते. धर्मगुब्धर्मकृद्धर्मी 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 सदसत्क्षरमक्षरम् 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 अविज्ञाता सहस्रांशुः अविज्ञाता सहस्रांशुः अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः विधाता कृतलक्षणः विधाता कृतलक्षणः धर्मगुब्धर्मकृद्धर्मी
there are three Mahaprana dhakaras are there. Dharma, Gub Dharma, Krit Dharmi. All in all the places, stress the dhakara. Dharma, Gub Dharma, ba and half ba and dha, Gubdha, Dharma, Gub Dharmi, Dharma, Krit Dharmi, dha and Mahaprana dha. Dharma, Gub Dharma, Krit Dharmi. Dharmi is ma and ikara, me, dirgha and refa. Dharmi, sadasat, ksharamaksharam, avijnata, सहस्रांशुः vidhata, dha mahaprana, vidhata, krita lakshanah. Some people also make this as lakshmanah. It is not lakshmanah, it is lakshanah, krita lakshanah. Dharma gub dharma krit dharmi sadasat ksharamaksharam. Dharma gub dharma krit dharmi sadasat ksharamaksharam. Dharma gub dharma krit dharmi sadasat ksharamaksharam. Avijnata sahasramshuh vidhata krita lakshanah. Avijnata sahasramshuh vidhata krita lakshanah. Avijnata sahasramshuh vidhata krita lakshanah. Dharma gub dharma krit dharmi sadasat ksharamaksharam. Avijnata sahasramshuh vidhata krita lakshanah. Dharma gub dharma krit dharmi sadasat ksharamaksharam. Avijnata sahasramshuh vidhata krita lakshanah. Dharma gub dharma krit dharmi sadasat ksharamaksharam. Avijnata sahasramshuh vidhata krita lakshanah. Gabhastine missattvasthah गभस्तिनेमिः सत्त्वस्थः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः सिंहो भूतमहेश्वरः सिंहो भूतमहेश्वरः आदिदेवो महादेवः आदिदेवो महादेवः आदिदेवो महादेवः देवेशो देवभृद्गुरुः देवेशो देवभृद्गुरुः देवेशो देवभृद्गुरुः गभस्तिनेमिः सत्वस्थः नेमिः visarga followed by sakara, hence it will there will be an additional sakara that comes there. Gabhastinemis sattvastha. Bha is Mahaprana. Sa, there are two sakaras are there. Sattvastha, again here two ta and va. Tva, sattva stha. Half sa and tha Mahaprana. Gabhasti nemi sattvastha. That's how it needs to be pronounced. Simho Bhuta Maheshwaraha. Bhuta Bha is Mahaprana. Ukara Dirgha there. Bhuta Maheshwaraha. Adidevo Mahadevaha. Devesho Deva Bhridguruhu. Bha is Mahaprana. Bhridguruhu. Gabhastine Missattvasthaha. भूतमहेश्वरः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः
गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः आदिदेवो महादेवः देवेशो देवभृद्गुरुः आदिदेवो महादेवः देवेशो देवभृद्गुरुः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता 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 कपीन्द्रो भूरि दक्षिणः कपीन्द्रो भूरि दक्षिणः कपीन्द्रो भूरि दक्षिणः Uttaro, there is two ta there. Uttaro, Gopatihi, Gopta, Gopatir, Gopta, Pa and Ta, Gopta, Jnanagamyaha, Puratanaha. Visarga followed by Pakara, hence it will be Jnanagamyah Puratanaha. Sharira, Bhuta, Bha Mahaprana, Ukara, Bhuta, Bhridbhokta. There are two Mahapranas are there, Bhr and Bhridbhokta, K and Ta, Bhokta, Kapindro, Bhuri Dakshinaha, Bhu again Mahaprana and Ukara, Bhuri Dakshinaha. Uttaro Gopatir Gopta, Jnanagamyah Puratanaha. उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः उत्तरो
ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः सोमपोमृतपः सोमः सोमपोमृतपः सोमः पुरुजित् पुरुषत्तमः पुरुजित् पुरुषत्तमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धः विनयो जय सत्यसन्धः विनयो जय सत्यसन्धः दाशार्हः सात्वतां पतिः दाशार्हः सात्वतां पतिः दाशाः सात्वतां पतिः Ishanvi, looks like your network is also some issue. Maybe you can log out and log in again. This is the time Shivani will keep telling. Shivani. Somapo mritapas somaha. Somapo, this is one, chant it as one single word. Somapo mritapas somaha. There is two sakaras there. Somaha. Mritapaha somaha. Mritapas somaha. Amritapas somaha. Somapo mritapas somaha. Purujit purusattamaha. Again here two takaras. Purusattamaha. Vinayo Jayah Satyasandaha. Jayas Satyasandaha. Again here two sakaras. Tya Satya Sandhaha. Dha is Mahaprana. Dasharhaha Satvatam Patihi. Dasharhas Satvatam Patihi. So here in the first line, the first pada, Amruta Sopam. Somapo Mrutapas Somaha. Here in the third pada, Jayas Satya Sandhaha. In the fourth pada, Dasharhas Satvatam Patihi. So in all the places, please chant it, note and please chant it correctly. Somapomritapas somaha. Purujit purusattamaha. सोमपोमृतपः सोमः पुरुजित् पुरुषत्तमः सोमपोमृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः सोमपोमृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः सोमपोमृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः सोमपोमृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः. Now I guess my network problem came back. Okay. जीवो विनयिता साक्षी जीवो विनयिता साक्षी जीवो विनयिता साक्षी मुकुन्दोमित विक्रमः मुकुन्दोमित विक्रमः
मुकुन्दोऽमितविक्रमः अम्भो निधिरनन्तात्मा अम्भोनिधिरनन्तात्मा अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः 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 जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भो निधिरनन्तात्मा भ is Mahaprana, again dha is Mahaprana. Ambho निधिरनन्तात्मा महो दधिशयोन्तकः dha is Mahaprana. महो दधिशयोन्तकः न and ta anta antakah दधिशयोन्तकः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अम्भोनिधिरदन्तात्मा महोदधिशयोऽन्तकः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः जीवो विनयिता साक्षी मुकुन्दोऽमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यः अजो महार्हः स्वाभाव्यः अजो महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः आनन्दो नन्दनो नन्दः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः सत्यधर्मा त्रिविक्रमः अजो महार्हः स्वाभाव्यः महार्हः स्वाभाव्यः भा महाप्राणा and here two sakaras महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा ध महाप्राणा सत्यधर्मा त्रिविक्रमः अजो महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः अजो महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः अजो महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः
आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। कृतज्ञो मेदिनीपतिः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः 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 महाशृङ्गः तान्तकृत्। महाशृङ्गः कृतान्तकृत् महाशृङ्गः कृतान्तकृत् महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। मेदिनी नी दीर्घ मेदिनीपतिः। त्रिपदस्त्रि स त एंड र त्रिपदस्त्रिदशाध्यक्षः ध महाप्राण इट इज हाफ ध दशाध्यक्षः। महाशृङ्गः कृतान्तकृत्। महाशृङ्गः कृतान्तकृत्। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत्। त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत्। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः महावराहो गोविन्दः महावराहो गोविन्दः सुषेणः कनकाङ्गदी। सुषेणः कनकाङ्गदी सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुह्यो गभीरो गहनः गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः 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 महावराहो गोविन्दः सुषेणः कनकाङ्गदी
Sushenah Kanakangadi, when we chant together. Guhyo Gabhiro Bha Mahaprana Gabhiro Gahanah Guptashchakra Gadadharah. Gupta Pa and Ta, Chakra Sha and Cha, Guptashchakra Ka and Ra, Gadadharah Dha Mahaprana. Mahavaraho Govindah Sushenah Kanakangadi. महावराहो गोविन्दः सुषेणः कनकाङ्गदी महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्र गदाधरः. गुह्यो गभीरो गहनः गुप्तश्चक्र गदाधरः गुह्यो गभीरो गहनः गुप्तश्चक्र गदाधरः महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्र गदाधरः. महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्र गदाधरः महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्र गदाधरः वेधास्वाङ्गोजितः कृष्णः वेधास्वाङ्गोजितः कृष्णः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः दृढः सङ्कर्षणोच्युतः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः वेधाः स्वाङ्गोजितः वेधास्वाङ्गोजितः कृष्णः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः दृढः ढ महाप्राण दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वेधास्वाङ्गोजितः कृष्णः दृढसङ्कर्षणोच्युतः वेधास्वाङ्गोजितः कृष्णः दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः
वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी भगवान् भगहानन्दी भगवान् भगहानन्दी वनमाली हलायुधः वनमाली हलायुधः वनमाली हलायुधः आदित्यो ज्योतिरादित्यः आदित्यो ज्योतिरादित्यः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः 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 भगवान भ महाप्राण भगः नंदी अगेन भ महाप्राण नंदी ईकार दीर्घ वनमाली अगेन माली मा इज ऑल्सो दीर्घ लकार ली इज ऑल्सो दीर्घ हलायुधः ध महाप्राण आदित्यो ज्योतिरादित्यः सहिष्णुः गतिसत्तमः सहिष्णुर्गतिसत्तमः भगवान् भगः नंदी वनमाली हलायुधः भगवान् भगहानन्दी वनमाली हलायुधः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान् भगः नंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः 51 to 60 धर्मगुब्धर्मकृद्धर्मी शिवानी शक्यते वा आम् महोदय धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृत्कुरुः उत्तरो गोपतिर्गोप्ता
ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजित् पुरुसत्तमः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाग्यः जिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः. We'll stop here for today's class. As suggested in the last class, the request is that maybe 1 or 2 days after the class, the recording of this will be uploaded on the course page and also simultaneously on YouTube. If you search for Vishnu Sahasranama Batch 3 Vyoma, you will get the recordings. So my sincere request is that please go click on the link and then listen to the recordings once, twice or so before the next class. Then it will be easy for you to kind of chant easy, like a practice. It will be easy. So my sincere request is please do log in, see the recording and hear to the recording. So you can, even when you're doing some work, also you can kind of play the recording and you can keep hearing. That will be helpful in terms of learning to chant in the right way. That will be very helpful. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांतिः. सर्वं श्री कृष्णार्पणमस्तु. राम राम राम. See you all in the next class. राम राम राम.